कर्माणि यस्य सकलेन्द्रियवृत्तिमन्ति पश्यन्ति कान्ति कलयन्ति चिरं जगन्ति आनन्दचिन्मय सदुज्ज्वल विग्रहस्य गोविन्दमादिपुरुषं तमहं भजामि अद्वैतमच्युतमनादिमनन्तरूपम् आद्यं पुराणपुरुषं नवयौवनं च वेदेषु दुर्लभमदुर्लभमात्मभक्तौ गोविन्दमादिपुरुषं तमहं भजामि पन्थासु कोटिशतवत्सरसम्प्रगाम्यो वायो रथापि मनसो मुनिपुङ्गवानां सोऽप्यस्ति यत्प्रपदसिम्यविचिन्त्य तद्वे गोविन्दमादिपुरुषं तमहं भजामि एको प्रसौरचयितुं जगदण्डकोटिं यच्छक्तिरस्ति जगदण्डचयाय दन्तः अण्डान्तरस्थ परमाणुचयान्तरस्थं गोविन्दमादिपुरुषं तमहं भजामि यद्भावभावितधियो मनुजाः सदैव सम्प्राप्य